ओम दशस्यामाद्यावा दशसेन्द्रावृहस्पति दशभोवष्टं दशमाप्रतिदग्धता उपवस्त्रं समर्पयामि जगं पवित्रं परमोपवित्रं प्रजापतियश्चन्मदं पुरस्तात् जगं पवित्रं समर्पयामि ईश्वरी सर्वभूतानां ओम सिंदूरे वरदने पुष्पे वसति लक्ष्मी लक्ष्मी वसति लक्ष्मी वसति सौमे सर्वमनस्य ओम अधिपति वरुणस्य तन्वनमसि वरुणस्य तन्व शब्दनित्य वरुणस्य रोता सदनमसि वरुणस्य रोता सदनमसि वरुणस्य रोता सदनमसि रजसा वर्तमाहन निवेशय नमतमचेन हिरणायन सवितारथेन देवयानि भुवनानि पश्यन् आदित्यादि रविन्द्रमवितारविन्द्रमहवे हवेशो हवसो रवीन्द्रमह्यामि शुक्रं पुरोहितमिन्द्रं स्वस्ति न जदग्रामणे जदरण्ये जदच्छाये जदवाये जद इन्द्रे ग्रामदेवताय द्वादश देवताभ्यो सकलीकरणापकुण्ठन कमलासने कमलया सेनया लक्ष्मी नरसिंह खंबले।